ओम श्री परमात्मने नमः। अथ सप्तमोऽध्यायः। ज्ञानविज्ञानयोगः। श्रीभगवान् उवाच। मय्यासक्तमनः पार्थ योगैर्युञ्जन्मदाश्रयः असंशयं समग्रं माम् यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदौ वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमनुशिष्यते। मनुष्याणां सहस्रेषु कच्चिद्यतति सिद्धये यततामसि सिद्धानां कच्चिन्न कच्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्नाः प्रकृतिरस्तथा। अपरेयमितस्त्वन्याम् अहरेयमितस्त्वन्याम् प्रकृतिविद्धि मे पराम्। जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद् एतद्योनीनि भूतानि सर्वाण्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा। मत्तः परन्तन् नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशि सूर्ययोः। प्रणवः सर्ववेदेषु सप्तके पौरुषनृषु। पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बलं बलवतां चाहं कामरागविवर्जितं। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावः राजसास्तामशास्त्रये मत्त एवेति तान् विद्धि न त्वाहन्तेषु ते मयि। त्रिभिर्गुणमैर्भावैः एभिः सर्वमिदं जगत् मोहितन्नाभिजानाति मामेभ्यः परमव्ययम्। देवी हेषा गुणमयी मम माया दुरत्यया। मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः। मा मायया प्रहृतज्ञानाः असुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन। आर्तो जिज्ञासुर आर्तो जिज्ञासुरर्धारी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः। उदारः सर्व एवैते ज्ञानितात्मैव मे मतम्। आस्थितः स हि युक्तात्मा मामेवानुत्तमं गतिम्। बहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति समहात्मा सुदुर्लभः।
कामैस्तैस्तैर्हृतज्ञानाः प्रपदन्त्येन्यदेवताः तं तन्नियममास्ताय प्रकृत्या नियता स्वया यो यो यायां तनुं भक्ताः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विददाम्यहम् ततया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषाम् तद्भवत्सल्पमेधसाम् देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तौ व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तः मम ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् आध्यात्मं कर्म चाखिलम् साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्यक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ अष्टमोऽध्यायः। अक्षरब्रह्मयोगः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः श्रीभगवान् उवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरः निसर्गः कर्म संज्ञितः अधिभूतं क्षरो भावः पुरुषच्चादिदैवतम् अधियज्ञोऽहमेवात्र Very देहे thank you for using the देहे Google Pay. देहे Thank you for using the देहभृतावर Google Pay. ಯಾರಪ್ಪ ಅದಕ್ಕೆ ನೋಡಿ ಕಾಲೇ ಚ ಎಲ್ಲಿ ಬಂತು? ಬಂತು ಈಗ ಒಂದು ಮೆಸೇಜ್ ನೋಡಿ. ಅಂತಕಾಲೇ ಚ ಮಾಮೇವ ನೋಡಿ ಸ್ಮರನ್ ಥ್ಯಾಂಕ್ ಯು ಫಾರ್ ಭುಕ್ತ್ವಾ ಕಲೇವರಂ ಯಃ ಯಃ ಪ್ರಯಾತಿ ಸಮದ್ಭಾವಂ ಯಾತಿ ನಾಸ್ಯತ್ರ ಸಂಶಯಃ ಯಯ್ಯೌ ವಾಪಿ ಸ್ಮರನ್ ಭಾವಂ ಏನಲ್ಲ ಅಲ್ವಾ ಯಜತ್ಯಂತೆ ವತ್ಸರಂಗೆ ಕಲೇವರಂ ಲಾಸ್ಟ್ ಶ್ರೀಲತಾ. तन्तमेवैति कौन्तेय सदा ತಡಿ तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुज्य च मय्यर्पितमनो बुद्धिः मामेवैष्यस्य संशयम् ಕೆಲಸ अभ्यासयोगयुक्तेन ಏನ್ ತೊಂದ್ರೆ ಇಲ್ಲ. चेतसा ಅಲ್ಲ नान्यगामिना ಬಿಟ್ರೆ ಯಾರು परमम्
పురుషం దివ్యం ಇವಳು యాతి ಆದ್ರೆ పార్థాను ಇವಳು ಅದ చింతయన్. ಧ್ಯಾನದಿಂದ 6 ಮಾಡ್ಬಿಟ್ಲು. ಈ 7, 8, 9 ಮಾಡ್ಬಿಡ್ಲ ಅಂತೆ. ಬಟ್ಟೆ ಚೇಂಜ್ ಮಾಡ್ಕೊಂಡ್ ಬಂದೆ. ನಾನು ಒಂಚೂರು ಲೋಡ್ ಆಗ್ತಿರುತ್ತೆ ರೆಕಾರ್ಡಿಂಗು. ಅದೇ ಶರ್ಟ್ ಎಲ್ಲ ಮಾಡಬೇಡ. ಬೇಗ ಬೇಗ ಇರ್ತದೆ. ಮಹೋದಯ ತುಂಬಾ ಒಳ್ಳೆಯವರು ನೀವು. కవిం పురాణమనుశాసితారం అనోరణీయా సమనుస్మరేత్యః సర్వస్య దాతారమచింతరూపం ఆదిత్యవర్ణం తమసః పరస్తాత్ ప్రయాణకాలే మనసాచలేన భక్త్యా యుక్తో యోగబలేన చైవ భ్రువోర్मध्ये ప్రాణమావేశ్య సమ్యక్ సతం పరం పురుషముపైతి దివ్యం యదక్షరం వేదవిదో వదంతి విశంతి యద్యతయో వీతరాగాః యదిచ్ఛంతో బ్రహ్మచర్యం చరంతి తత్తే పదం సంగ్రహేణ ప్రవక్ష్యే సర్వద్వారాణి సంయమ్య మనోహృది నిరుధ్య చ మూర్ధ్యాదాత్మనః ప్రాణం అస్థితో యోగధారణాం ఓమిత్యేకాక్షరం బ్రహ్మ వ్యాహరం మామనుస్మరం యః ప్రయాతి త్యజన్ దేహం స యాతి పరమాం గతిం అనన్యచేతాః సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభః పార్థ యుక్త్యయుక్తస్య యోగినః మాముపేత్య పునర్జన్మ దుఃఖాలయమశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః ఆ బ్రహ్మ భువనాలోకాః పునరావర్తినోऽర్జున మాముపేత్య తు కౌంతేయ పునర్జన్మ న విద్యతే సహస్రయుగ పర్యంతం అహర్యద్బ్రహ్మణో విదుః రాత్రియే యుగ సహస్రాంతాం దేహోరాత్రవిదో జనాః అవ్యక్తద్వ్యక్తయः సర్వాః ప్రభవంత్యహరాగమే రాత్యాగమే ప్రలీయంతే తత్రైవావ్యక్తసంజ్ఞకే భూతగ్రామः స ఏవాయం భూత్వా భూత్వా ప్రలీయతే రాత్యాగమే వశః పార్థ ప్రభవత్యహరాగమే పరస్తస్మాత్తు భావోన్యో వ్యక్తో వ్యక్తాత్ సనాతనః యస్స సర్వేషు భూతేషు నశ్యత్సు న వినశ్యతి అవ్యక్తోక్షరయుక్తః తమాహుః పరమాం గతిం యం ప్రాప్య నివర్తంతే తద్ధామ పరమం మమ పురుషः స పరః పార్థ భక్త్యా లభస్వనన్యయా యస్యాంతస్థాని భూతాని येन సర్వమిదం తతం తత్ర కాలే త్వనావృత్తిం ఆవృత్తిం చైవ యోగినః ప్రయాతా యాంతి తం కాలం వక్ష్యామి భరతర్షభ అగ్నిర్జ్యోతిరః శుక్లః షణ్మాసః ఉత్తరాయణం తత్ర ప్రయాతా గచ్చంతి బ్రహ్మ విదో జనాః ధూమో రాత్రిస్తథా కృష్ణః షణ్మాసా దక్షిణాయనం తత్ర చాంద్రమసం జ్యోతిః యోగి ప్రాప్య నివర్తతే శుక్లకృష్ణే గతి హేతే జగతః శాశ్వతే మతే ఏకయా యాత్యనావృత్తిం అన్యయా వర్తతే పునః నైతే శృతి పార్థ జానన్ యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున
वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदौ विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ नवमोऽध्यायः। राजविद्या राजगुह्ययोगः। श्रीभगवान् उवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानौ विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात् राजविद्या राजगुह्यम् पवित्रमिदमुत्तमम् प्रत्यक्षा प्रत्यक्षावगमन् धर्म्यम् सुसुखं कर्तुमव्ययम् अश्रद्धधानाः पुरुषाः धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि मया ततमिदं सर्वम् जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थः ममात्मा भूतभावनः यथा यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् यथा सर्वाणि भूतानि मत्स्थानीत्युपरा मत्स्थानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति यामिकाम् कल्पक्षये पुनस्तानि कल्पादो विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिनं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तः मनुभूतमहेश्वरम् मोघकर्मणः मोघज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भज भज भजन्त्यनन्यमानसः ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्येन यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाज्यं महमग्निरहं हुतम् पिताहमस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः रुक्षामयदुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभव प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यहमहौ वर्षं निगृहाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोपमाः पूतपापाः
यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मर्त्यलोकौ विशन्ति एवं त्रैधर्ममनुप्रसन्नाः गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वज्ञाना भोक्ता च प्रभुरेव च न तु मामाभिजानन्ति तत्त्वेन तश्च्यवन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्याः यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतः तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् तत्तपस्यसि कौन्तेय तत् तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि तमोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारः भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा श्वचच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तौ प्रणश्यति मां हि पार्थ व्यपाश्रित्य येऽपि येऽपि स्युः पापयोनः श्रेयो वैश्यास्तथा शूद्राः तेऽपि यान्ति परां गतिम् किं पुनर्ब्रह्मणः पुण्याः भक्ता राजर्षयस्तथा अनित्यमसुखल्लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैश्यसि युक्तैवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः।